श्रीगणेशाय नमः। श्रीगुरुभ्यो नमः। श्रीसरस्वत्यै नमः। हरिः ओम्। अस्य श्रीविश्वावसु नाम संवत्सरस्य उत्तरायणे शिशिरऋतौ फाल्गुणमासे शुक्लपक्षे अद्य एकादश्यां वासराद्वासरस्तु भार्गववासरे अद्य दिवसनक्षत्रे आरिद्रानक्षत्रे महानक्षत्रे शततारानक्षत्रे कुंभस्थिते श्रीसूर्ये मिथुनस्थिते चंद्रे मिथुनस्थिते देवगुरौ मीनस्थिते शनेषु शेषेषु गृहेषु यथा यथा स्थानानि तत्सु आयुष्मान्नाम योगे वणिजनामकरणे एवं गणविशेषणविशिष्टायां शुभतिथौ तिथेश्च श्रियमाप्नोति वारादायुष्यवर्धनं नक्षत्राद्धरते पापं योगाद्रोगनिवारणं करणात् कार्यसिद्धिं च पञ्चाङ्गफलमुत्तमम् इत्येतानि स्मरन् नित्यं गङ्गास्नानफलं लभेत्। लोकाः समस्ताः सुखिनो भवन्तु, सर्वे जनाः सुखिनो भवन्तु। श्रीकृष्णार्पणमस्तु। हरिः ओम्। स्वस्ति।